रत्नसानुशरासनं रजिताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पंचपादपपुष्पगन्धिपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारुणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गसीकरसिक्तसीतजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपन्त्रिगुणात्मकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसकम्बवाक्षभुजङ्गहारविभूषितं शैलराजसुतापरिष्कृतचारुवामकळेबरं क्षेळनीलगलं परस्मेदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं दुरितापहं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलापदामपहारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमच्युतान्निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात् परमप्रमेयमनुपमं सोमवारिनभोहुतासन सोमपाज्यकिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायकं पुनरेव पालनतत्परं संहरन्तुमभिप्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निसङ्गणनादयूधसमावृतं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपन्त्रिगुणात्मकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः संसारसर्पदुष्टानां जन्तूनामविवेकिनां चन्द्रशेखरपादाभ्या स्वर्णं परमौषधं रुद्रं पशुपतिं स्थाणुं नीलकण्ठं मापतिं नमामि शिरसा देवं किन्नो मृत्यः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवं किन्नो मृत्यः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किन्नो मृत्यः करिष्यति शिवेशानमहादेवा वामदेव सदाशिवा कल्पायुर्देहि मे पूर्णं यावदायुररोगतां मार्कण्डेयकृतमृत्युञ्जय स्तोत्रं सम्पूर्णम्।